स्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीता रामचन्द्रोदेवता ीताशक्तिः श्रीमान् हनुमान् कीनकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः जाये दानुबाहुं धृतशरधनुषं बद्धपद्मासनस्तम् పీతమ్ వాసో వసానాం నవకమలదళ స్పర్ధి నేట్రం ప్రసన్నాం వామాంకా రూడసీతా ముక కమలమిలలో రామచంద్రం రామచంద్రం చరిత రఘునాథస్ శతకోటి ప్రవిస్తరం ఏకైకమక్షరం పుంస మహాపాతకనాశనం ధ్యానీ నీలోపల శ్యామం రామం రాజీవలోచనం जालकीलक्ष्मणोपेतं जटामकुटमण्डितं सासितूण धनुर्वाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रा तु माविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञ पापग्नीं सर्वकामदां शिरो मे राघव पातु पालं दशरथात्मजः कौसल्यो दृशौ पातु विश्वामित्रप्रियकृती भ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुधपातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदगृहजित् मध्यं पातु सी नापिं जाम्बवदाश्रयः सुग्रीवेशकटिपातु सद्दिनीहनुमत्प्रभु पुरुरभूतमपातु रक्षकुलविनाशकृत् जनुनीसेतुकृत्पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीधः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाम्य सुकृती पठेत् सचिराय सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिण चर्मचारिणः न द्रष्टुमपि शक्तास्ति रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापै भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयत्तस्य करस्ता सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताजः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् पात्रः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रीलोकानां रामः श्रीमांसनः प्रभुः तरुणारूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीराकृष्णाञ्जिनाम्बरौ पलमालसिनौ दातौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्थ्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्तानां श्रेष्ठा सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेता नो रघुत्तमौ आत्तसज्जधनुषा मिघस्पृशा वक्षया सुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा व्रगतः पदि सदैव गच्छतां सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोराधन्नश्च राम पातु रामो दाशरथसूरो लक्ष्मणानुचरो बली काकुत्सपुरुषः पूर्णः कौसल्ये यो रघोत्तमः नानाराक्षसवीरसूरनिधने महानायकम् कौसल्यतनयं, पवित्रचरितं वन्दे बुधश्यामलं दैत्यानां नाशनार्धं करधृतधनुषं शिष्टरक्षार्धपाणिं योगीनां कमलदयावीक्षणं भक्तबन्धुम् वेदान्तवेद्यो यज्ञेश पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमानप्रमेयपराक्रमः इत्येतानि जपे नित्यं मध्यक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवासनं स्तुवन्ति नाम बृद्धिव्यै न ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं कातुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रसत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सकारामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणे यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूधमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भव बीजाना मार्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमनिःसदा विजयते रामं रामेशं भजे रमेणा विहत रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्याजो सस्पृहं रामे चित्तलयः सदा भवतु मे भो रामामुद्धरं श्रीराम राम, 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 राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं वरानने, इति श्रीरामरक्षास्तोत्रं सम्पूर्णम्